सत्रे अस्मिन् भवतां भवतीनां च हार्दं स्वागतम् अभिनन्दनं च करोमि। अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य परम विद्वांसाः अस्मन्मध्ये समागताः सन्ति। श्रीमन्तः कृष्णकुमार महाभागाः। एते महाभागाः श्रीकृष्णपाण्डेय विद्यालये उत्तर प्रदेशे संस्कृत विभागे सहायकाचार्य पदं समलङ्कुर्वन्ति। भवताम् अभिनन्दनं वर्तते अस्मिन् सत्रे। वन्दे वाणी विनायकौ सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। मातु सरस्वत्याः कृपाप्रसादं प्राप्तुं सरस्वती वन्दनायै हिमांशु शुक्ला महोदयम् आह्वयामि। महोदय आगत्य सरस्वती वन्दनां कुर्वन्तु इति। हिमांशु महोदयः।
शारदा वंदनां कर्तुं सादरं धन्यवादाः। अस्मिन् क्रमे अहम् अंजलि भगिनीम् आह्वयामि अत्र आगत्य संस्थान गीतिकां प्रस्तौतु इति। अंजलि भगिनी। नमो नमः सर्वेभ्यः। श्रुतिसार भार विचार भारं ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषिमुनि महापुरुषादि भूषित संस्कृतं जनयत् श्रुतं संस्थानमेतदयतु भुवि उत्तरप्रदेशजमद्भुतं वसुधादिकवि कमनीय रचना सारकं गुणिमन्दिरं भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापम दर्शयत् कवि संश्रितं संस्थानमेतज्जयतु भुवि उत्तर प्रदेशजमद्भुतं प्राकृत कवित्व विकासकं मृदुपालि काव्य विभावकं पुरुषार्थ पथ संसर्जकं प्रादेशिकं गुरु दर्शकं भाषा प्रसारण धर्मलीनं लौकिकं बुध भावितं संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतं योग प्रयोग पुरोहिता दिसुराष्ट्र वैभव रक्षकं निद्रानिमीलित चक्षुषां द्रुतमेव नेत्र विमोचकं साहित्य दर्शन मूल भित्ति नवीन कवि गुण शोधकं संस्थानमेतज्जयतु भुवि
उत्तरप्रदेशजमद्भुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। धन्यवादः। सुमधुरं संस्थान गीतिकां गीतवत्यै भगिन्यै सादरं धन्यवादाः। प्रणतिभावै व्याहरामः स्वागतं शुभवन्दनम्। समागतानां स्वागतं कर्तुं समन्वयकः तथा च अस्माकं संरक्षकः श्रीमन्तः दिव्यरञ्जन महोदयं सादरं प्रार्थयामि यत् आगतानाम् अतिथीनां महोदयानां स्वागतं कुर्वन्तु इति। वंदे संस्कृतमातरम्। महोदयं हर्षस्य विषयः यत् उत्तरप्रदेशसंस्कृतसंस्थानेन सञ्चालितायाः भाषाशिक्षणकक्षायाः अन्तर्गतं प्रेरणासत्रम् एतत् समायोज्यते। तत्र अद्य ये प्रेरकाः सन्ति येषां मार्गदर्शनं वयं समेपि प्राप्स्यामः ते वर्तन्ते अस्माकं डॉक्टर कृष्णकुमार महोदयः। एते महोदयः सम्प्रति कृष्णपाण्डे विद्यालय वस्ति जनपदे सहायकाचार्यपदम् अलङ्कुर्वाणः सन्ति। एते स्वयमेव संस्कृतमातुः स्तवकाः सेवकाश्च। महोदयः संस्कृतभारती संगठने विभिन्न दायित्वानां निर्वहणं कुर्वन्तः संस्कृतमातुः सेवाम् अकुर्वन्। तत्र अवधप्रान्ते विभागसंयोजकाः आसन्, मेरठे शिक्षणप्रमुखाः आसन्। प्रायः 4 वर्षाणि यावत् पूर्णकालिकत्वेन कदाचित् भवन्तः जानीयुः यत् पूर्णकालिकाः इत्युक्ते व्यक्तिगतं जीवनं विहाय केवलं सांगठनिकं जीवनं ये यापयन्ति ते पूर्णकालिकाः इत्युच्यन्ते। तादृशं जीवनं महोदयाः यापितवन्तः। एतेषां महोदयानाम् अहम् उत्तरप्रदेशसंस्कृतसंस्थानपक्षतः हार्दं स्वागतं व्याहरामि। अथ च अस्मन्ये निर्देशकाः वर्तन्ते, येषां निर्देशने सर्वापि योजनाः प्रचलन्ति। तेषां निर्देशकानामपि अस्माकमेव सत्रे हार्दं स्वागतं व्याहरामि। अथ च अस्माकं संस्थानस्य येपि श्रद्धेयाः पदाधिकारिणः सन्ति, समन्वयकाः सन्ति, अथ च ये अस्माकम् अहर्निशं सेवायां रताः सुयोग्याः प्रशिक्षकाः वर्तन्ते तेषाम्, अथ च यान् विना एषा कक्षा कदाचित् न संभवेत्, यान् विना एषा योजना कदाचित् सफली न भवेत्, तादृशाणाम् अस्माकं समेषामपि विद्यार्थिनाम् अहं हार्दं स्वागतं व्याहरामि। यद्यपि भवन्तः समेपि संस्थानेन सह सुपरिचिताः एव अहं मन्ये, पुनरपि किञ्चित् सामान्येन संस्थानस्य कार्याणि अत्र अहं प्रस्तौमि। यदा प्रभृति संस्थानस्य स्थापना अभवत् तदारभ्य एकमेव लक्ष्यं यत् संस्कृतभाषायाः प्रचारप्रसारः येन केन प्रकारेण वा भवेत्, संस्कृतभाषायाः प्रचारप्रसारः भवेत्। संस्कृतभाषा अस्माकं दैनन्दिनी व्यवहारिकी भाषा भवेत् इति धिया संस्थानमाध्यमेन बह्व्यः योजनाः प्रचलन्ति। तासु योजनासु एका इयं योजना ऑनलाइन माध्यमेन संस्कृतभाषाशिक्षणकक्षाः।
अनया योजनया प्रतिमासं 20 दिवसात्मकम् एकं सत्रं प्रचलति। तत्र स्तरद्वये विभाजितम् एतत् सत्रं प्रथमस्तरीयकक्षाः द्वितीयस्तरीयाश्च कक्षाः। तत्र आदिवसं प्रातः 8 वादनात् आरभ्य रात्रौ 9 वादनपर्यन्तं पृथक् पृथक् समये कक्षाः प्रचलन्ति। तत्र ये संस्कृतं शिक्षितुं पठितुं वा इच्छन्ति ते स्वसौविध्यानुगुणम् अत्र समागत्य पञ्जीकरणं कारयित्वा पुनः शिक्षकेभ्यः ते पठन्तः सन्ति। न केवलं भारतात् अपि तु विदेशादपि अत्र जनाः अस्याः योजनायाः लाभं स्वीकुर्वन्तः वर्तन्ते। तथैव ऑफलाइन माध्यमेन संस्कृतं शिक्षयितुम् एका योजना सम्पूर्णे उत्तरप्रदेशे प्रचलति, गृहे गृहे संस्कृतम्। एषा योजना सम्पूर्णे उत्तरप्रदेशे प्रायः सर्वेषु जनपदेषु प्रचलति। तत्र ऑफलाइन माध्यमेन प्राथमिकविद्यालयेषु पाठशालासु एतादृशेषु स्थलेषु संस्कृतभाषाशिक्षणं प्रचलति। तस्य मुख्योद्देश्यं योजनायाः नाम यदस्ति तेन एव नाम्ना एव ज्ञानं भवति, गृहे गृहे संस्कृतं। बालाः छात्राः अस्माकं शिशवः यदा संस्कृतं वक्तुं पारयिष्यन्ति तदैव गृहे अपि जनाः संस्कृतं वक्ष्यन्ति एव। तथैव अस्माकं शास्त्राणि सन्ति, अस्माकं संस्कृते विद्याः भारतीयविद्याः नीताः सन्ति। ताः विद्याः सुरक्षिताः भवेयुः, अथ च आयस्य तत्र अवसरः अपि लभेत्। अतः अन्यापि योजना यथा योग प्रशिक्षणं, पौरोहित्य प्रशिक्षणं, ज्योतिष प्रशिक्षणम् इत्यादि तत्र इत्यादयः योजनाः प्रचलन्ति। तथैव अस्माकं छात्रेषु उत्साहवर्धनाय छात्राणां कृते प्रतियोगिताः, संस्कृतगोष्ठ्यः, सम्मेलनानि, विदुषां सम्माननं, गुरूणां सम्माननं, पत्रपत्रिकाणां प्रकाशनम् इत्यादीनि बहूनि कार्याणि संस्थानमाध्यमेन जायमानानि सन्ति। तत्र भवन्तः समेऽपि सहायकाः। एतदर्थं पुनरेकवारं भवतां समेषां हार्दं स्वागतं व्याहरन् स्वां गिरां विरमामि। धन्यवादः। संस्थानस्य सारगर्भितं परिचयं दत्तवतेभ्यः महोदयेभ्यः सादरं धन्यवादं व्यवहरामि। अग्रे अस्माकं वर्गेषु ये प्रतिभागिनः पठन्ति तेषु केचन स्वस्य प्रतिभां प्रस्तुतं कर्तुम् इच्छन्ति। इदानीं तेषु अहं सर्वप्रथमम् अनुभवकथनाय सुनन्दा भगिनीम् आह्वयामि। अत्र आगत्य स्वकीयम् अनुभवं प्रस्तौतु इति। सुनन्दा भगिनी। धन्यवादः महोदयः। नमो नमः सर्वेभ्यः। मम नाम सुनन्दा अस्ति। अहम् उच्चमाध्यमिकविद्यालये वाणिज्यशाखायां शिक्षकरूपेण कार्यरत आसम्। तत्र अहम् अङ्केक्षणः तथा च वित्तकोशविषयद्वौ पाठयामि स्म। अधुना अहं संस्कृतभारत्याः कार्यकर्त्री अस्ति। 6 मासात् पूर्वम् अहं संस्कृतभारती आयोजितं पुण्यनगरीं 10 दिनात्मकसम्भाषणशिबिरं स्वीकृतवती। तदनन्तरम् अहं भाषाबोधनवर्गम् अपि स्वीकृतवती। अधुना अहं पुण्यनगरीं बालानां कृते बालकेन्द्रद्वौ चालयामि। मम सखी माम् उत्तरप्रदेश संस्कृत संस्थान लखनऊ संस्थे विषये उक्तवती। तदनन्तरम् अहम् अपि पञ्जीयनं कृतवती। गतमासे उत्तरप्रदेशराज्यस्य प्रथमस्तरीय संस्कृतभाषा शिक्षण कक्षां प्रशिक्षण प्राप्तवती। अधुना अहं संस्कृतभाषायाः स्तरवर्धितुं द्वितीयस्तरीय संस्कृतभाषा शिक्षण कक्षायां पठामि। अत्र ये शिक्षकाः सन्ति ते बहु उत्तमतया पाठयति।
विभक्तिरूपाणि तथा च लकाराणि सम्यक्तया अस्माकं पाठयति। छात्रजीवने अनुशासनस्य महत्त्वम् अस्ति, एतत् अहं वर्गे प्रतिदिनम् अनुभवामि। उत्तरप्रदेशसंस्थानद्वारा एतत् उपक्रमं स्तुत्य उपक्रमम् अस्ति। अस्माकं प्रधानमन्त्री नरेन्द्र मोदी महोदयः अपि संस्कृतभाषायाः प्रचारः प्रसारः कर्तुं अत्र तत्र गच्छति। ये परराज्ये गच्छति तत्र ते श्लोकान् अपि संस्कृतेन वदति। संस्कृतभाषा अस्माकं दैनन्दिनव्यवहारस्य भाषा भवेत् इति तस्य मनसि भावः अस्ति। अतः वयं सर्वे संस्कृत पठितुम् अतः तस्य अपि अहं भूरि भूरि धन्यवाद व्यवहरामि। उत्तरप्रदेश संस्कृत संस्थान लखनौ संस्थायां कोटि कोटि धन्यवाद व्यवहरामि। एतत् संस्था नैकानि उपक्रमाणि चालयति, तेषु संस्कृत संभाषण शिबिराणि एक उपक्रम। एतत् 22 दिनाङ्कपर्यन्तं सद्यस्क माध्यमेन प्रचलति। अहं निश्चयेन वदामि, अत्र पाठशालायाम् अध्ययनद्वारा यत् ज्ञानं वयं प्राप्नुमः तत् एव ज्ञानं भविष्ये अस्मान् संस्कृतभाषा पठनं पाठनं साहाय्यं करिष्यति। भविष्यत्काले अहं संस्कृतभारत्याः कृते शिक्षिकारूपेण साहाय्यं कर्तुम् इच्छामि। धन्यवादः महोदय। धन्यवादाः भगिन्यै। सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा नैवा क्लिष्टा न च कठिनः। अस्मिन् क्रमे अहं यथा वयं जानीमः यदा कदा अस्माभिः स्वस्य बुद्धिपरीक्षणमपि करणीयं। तदर्थमेव इदानीं प्रहेलिका कथनाय शोभा भगिनीं, विमल भगिनीं, रञ्जना भगिनीं च आह्वयामि। कृपया आगत्य भवत्याः अपि स्वस्य बुद्धिपरीक्षणं प्रदर्शयन्तु। वयमपि स्वस्य बुद्धिपरीक्षणं करिष्यामः। स्वागतं भवतीनाम्। नमो नमः महोदय। बहुशः धन्यवादान् व्याहरामि। नमो नमः। आगन्तुक अतिथिनः स्वागतम् अहं करोमि। रञ्जना महोदय, रञ्जना भगिनी, शोभा भगिनी, बहु समयानन्तरम् अद्य मिलनस्य अवसरः जातः। विमल महोदय, कृपया वीडियो ऑन करोतु। महोदय, कृतं मया। न दृश्यते? दृश्यते। चिरात् अनन्तरम् अद्य मिलनस्य अवसरः जातः। वार्तालाप अपि अभावे अस्माकं मन्मतेन अस्माकं बुद्धिः रेणुरूषिता जाता। अतो तस्य प्रक्षालनम्, आलोडनं, परिमार्जनम् अति आवश्यकम् अस्ति मन्मतेन। अतो अहं चिन्तयामि यत् अद्य प्रहेलिका माध्यमेन वयं स्वबुद्धि प्रक्षालनं कुर्मः। करोतु। अवश्यम् अवश्यं करोतु करोतु भगिनि। अस्तु अस्तु अस्तु। अहम् एका प्रहेलिका पृच्छामि। रञ्जना भगिनी, त्वम् उत्तरं ददातु। एकः चक्षुः न काकोऽयम्। बिलम् इच्छन् न पन्नगः। क्षीयते वर्धते चैव न समुद्रो न चन्द्रमा। वदतु तत् कोऽस्मि अहम्? चिन्तयामि। एकनिमिषं भगिनी। अस्य उत्तरः सूची च सूत्रयः। धन्यवादः। अति उत्तमम्, अति उत्तमम्। अधुना शोभा भगिनी पृच्छति।
वृक्षाग्रवासी न च पक्षिजातिः तृणं च शय्या न च राजयोगी अपीतवर्णो न च हेमधातुः आतश्च ताम्रः सुरसः क एषः। आपीतवर्णो आपीतताम्रः न आपीतवर्णो न च हेमधातुः। यावत् चिन्तयामि आपीतवर्णः न सुवर्णः। विमलमहोदय उत्तरं आम्रफलम् अस्ति वा? बहु उत्तमं, सम्यक् सम्यक्, धन्यवाद धन्यवाद। अधुना रञ्जना भगिनी पृच्छति। आम् शोभा भगिनी पृच्छामि वा? आम् शृणोतु। न तस्य आदि न तस्य अन्तः मध्ये यः तस्य तिष्ठति तवाप्यस्ति मवाप्यस्ति यदि जानासि तद्वद। एकनिमिषं महोदय। नयन सम्यक् सम्यक् अस्ति। सम्यक् उत्तमम् उत्तमम् उत्तमम्। अधुना रञ्जना भगिनी अहं पृच्छामि, पुनः पृच्छामि। पृच्छतु भगिनी। उत्तरं तु ददातु। वृक्षाग्रवासी न च पक्षिराजः। वृक्षाग्रवासी न च पक्षिराजः। त्रिनेत्रधारी न च शूलपाणि। त्वग्वस्त्रधारी न च सिद्धयोगी। जलं बिभ्रन् न घटो न मेघः। वदतु कोऽस्मि अहम्? चिन्तयामि चिन्तयामि एकनिमिषं। त्रिनेत्रधारी आम् नारिकेलः। सम्यक् सम्यक् बहु उत्तमं। बुद्धि आलोडिता जाता। धन्यवादः महोदय। अधुना शोभा महोदया पृच्छति। अहं पृच्छामि। विमला महोदय अहं पृच्छामि। पृच्छतु पृच्छतु। प्रायेण नीचलोकस्य कः करोतिह गर्वताम् आदौ वर्णद्वयं दत्त्वा ब्रूहि के वनवासिनः। के आदौ वर्णद्वयं दत्त्वा ब्रूहि वनवासिनः। ये वनवासी बिल्लाः सन्ति शबर्यः। शबर्यः बहु धन्यवाद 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 महोदय धन्यवाद। अधुना रञ्जना भगिनी पृच्छतु। आम् पृच्छतु। तत्परा अस्मि। शोभा भगिनी पृच्छामि वा? मां पृच्छतु पृच्छतु। प्रकाशः शीतलः यस्य कलाभिः च वर्धते तापः हरति सर्वेषां चकोरस्य प्रियसः कः? वदतु। चिन्तयामि। सर्वेषां चकोरस्य प्रियः सः। चकोरस्य प्रियः शीतल प्रकाशः शीतलः। एकनिमिषम् अहं चिन्तयामि। चन्द्रमा। सम्यक् सम्यक् सम्यक्। धन्यवादः। चिन्तयामि अनेन एव अस्माकं बुद्धिः परिमार्जिता जाता। न समयः अस्ति अतो अत्र एव समापयामि। धन्यवाद मीरा महोदय। नमो नमः। धन्यवादः। बहुशः धन्यवादाः। बहु सुन्दरतया भवतीभिः प्रस्तुतिं प्रस्तुतवन्तः। बहुशः धन्यवादाः। भवतीनां बुद्धिपरीक्षणं जातम्, अस्माकमपि बुद्धिपरीक्षणं जातं। धन्यवादाः। धन्यवादः। धन्यवाद। बहुशः धन्यवादान् व्याहरामि महोदय। धन्यवादाः। पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परमवैभवम्। अस्मिन् क्रमे
अहं प्रदीप महोदयम् आह्वयामि आगत्य स्वकीयम् अनुभवं प्रस्तौतु इति। प्रदीप महोदय। आम् अस्तु मत्तः धन्यवादः। वीडियो ऑन करोतु। धन्यवादः। हरि ओम्। सर्वेभ्यः नमो नमः। अहमस्मि भवताम् अन्तः पश्चिमबङ्गराज्यतः संस्कृतस्य एकः छात्रः। अहम् एकम् उपस्थापनं कर्तुम् इच्छामि। यद्यपि अहम् एकः संस्कृतस्य छात्रः अस्मि, तथापि पूर्वम् अहं संस्कृतेन पूर्णतया वक्तुं न अर्हामि स्म। किन्तु अधुना योगी सर्वकाराणां संस्कृतसंस्थानेन आयोजिताम् आभासीय द्वितीयस्तरीय संस्कृतसम्भाषणकक्ष्याम् आश्रित्य पूर्वापेक्षया अधिकं वक्तुम् अर्हामि संस्कृतेन एव। इतोपि मम एकम् अपरम् उपस्थापना भयम् अपि आस्थत् पूर्वं, किन्तु अधुना प्रेरणासत्रे बौद्धिकसत्रे वा प्रतिभागितां कृत्वा तत् उपस्थापना भयमपि पूर्वापेक्षया स्वल्पं जातमस्ति। इति एव मदीयम् अद्यतनम् अनुभववाचनम् उपस्थाप्य भवतां कृते साधुवादान् धन्यवादान् कृतज्ञताः च विज्ञाप्य अलमति विस्तरेण अहं विरमामि इति। नमो नमः। धन्यवादाः। भवतेऽपि बहुशः धन्यवादाः। अस्मिन्नेव क्रमे अहं गायत्री भगिनीम् आह्वयामि आगत्य वसन्तगीतं संस्कृतभाषायां प्रस्तौतु इति। गायत्री भगिनी। नमः सर्वेभ्यो। मोदते मधुमासो रसालतरो, मोद रोचते ऋतुराजो रसालतरो, मोदते मधुमासो रसालतरो, मन्दं मन्दं प्रवहति पवनः, मन्दं मन्दं प्रवहति पवनः, श्रूयते पिकनादो रसालतरो, मोदते मधुमासो रसालतरो, फाल्गुन मासे रमयति रमणः, फाल्गुन मासे रमयति रमणः, शोभते रतिकामो रसालतरो, शोभते रतिकामो रसालतरो, मोदते मधुमासो रसालतरो, मंजू मंजरी मदयति नित्यं, मंजू मंजरी मदयति नित्यं, दृश्यते मधुलासो रसालतरो, दृश्यते मधुलासो रसालतरो, मोदते मधुमासो रसालतरो, गूंजति मधुपः मधुरं मधुरं, गूंजति मधुपः मधुरं मधुरं,
सेवते मधुपानं रसालतरो सेवते मधुपानं रसालतरो मोदते मधुमासो रसालतरो सुखयति रसयति सायंकालः सुखयति रसयति सायंकालः मोहयतिरभिलाषो रसालतरो मोहयतिरभिलाषो रसालतरो मोदते मधुमासो रसालतरो श्रावं श्रावं गीतं ललितं श्रावं श्रावं गीतं ललितं जायते हृदिहासो रसालतरो मोदते मधुमासो रसालतरो पतति धरायां पर्णं पर्णं पतति धरायां पर्णं पर्णं श्रूयते नववाद्यं रसालतरो श्रूयते नववाद्यं रसालतरो मोदते मधुमासो रसालतरो शिवा भवतु शिव रात्रिः सततं शिवा भवतु शिव रात्रिः सततं प्रसरतु शम्भो विलासो रसालतरो मोदते मधुमासो रसालतरो गृहे गृहे रमते प्रियवासः गृहे गृहे रमते प्रियवासः राजते रस राजो रसालतरो मोदते मधुमासो रसालतरो शिवं भवतु होली परवेदं शिवं भवतु होली परवेदं पूजते शिव गौरी रसालतरो पूजते शिव गौरी रसालतरो मोदते मधुमासो रसालतरो रोचते ऋतुराजो रसालतरो। धन्यवादः। मोदते मधुमासो रसालतरु। बहु सुंदरम सुमधुरं गीतं गीतवत्यै भगिन्यै सादरं धन्यवादं व्यवहरामि। अत्र सर्वे ये केऽपि गीतं श्रुतवन्तः ते सर्वे आह्लादितः अभवन्। अस्मिन् क्रमे अधुना सः समयः आगतः यस्य वयं प्रतीक्षाम् औत्सुक्येन कुर्वन्तः स्म। अहं नाधिकं विलम्ब्य संस्कृतस्य परम विदुषः अस्मन्मध्ये समागतान्। अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य परम विद्वांसाः अस्मन्मध्ये समागताः सन्ति। श्रीमन्तः कृष्णकुमार महाभागाः। एते महाभागाः श्रीकृष्ण पाण्डेय विद्यालये उत्तरप्रदेशे संस्कृत विभागे सहायकाचार्य पदं समलङ्कुर्वन्ति। एतादृशान् देववाणी समुपासकान् मुख्य वक्तॄन् श्रीमन्तः कृष्णकुमार महोदयान् सादरं विनिवेदयामि यत् स्वमधुरवचोभिः अस्मान् अभिषिञ्चन्तु। श्रीकृष्णकुमार महोदयाः। हरि ओम्। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। ध्वनि आयाति? आम् आयाति। तत्रेऽस्मिन् समुपस्थिताः सर्वेपि सर्वेषामपि स्वागतम्। महाकविना भारविना स्वस्य काव्ये एकं नीतिसम्मतं वचनम् उक्तम्।
सतां सद्भिः सङ्गः कथमपि हि पुण्येन भवति। इत्युक्ते सज्जनानां सङ्गः बहु पुण्यस्य प्रभावेण एव भवति। यथा अद्यत्वे महाकुम्भः प्रचलति, सर्वे शृण्वन्ति, जानन्ति, पठन्ति तस्य विषये। तद्वदेव अयमपि एकः संस्कृतसङ्गमः एव अस्ति। अस्माभिः पूर्वं श्रुतम् आसीत्, यतोहि पिपासितः कूपं गच्छति, किन्तु अद्यत्वे रीतिः परिवर्तिता अस्ति। कूपः पिपासितं प्रति गच्छति, किन्तु कूपः न, इयं तु संस्कृतगङ्गाधारा अस्ति। धारा तु यत्र कुत्रापि गन्तुं शक्नोति, यतोहि जानन्ति सर्वे किं नाम गङ्गाधारा पूर्वम् अन्यत्र आसीत्, किन्तु भागीरथ प्रयासेन तेषां पूर्वजानां यत्र जाता आसीत्, क्षारं जातम् आसीत्, राख यत्र जातम् आसीत्, कपिल मुने शापवशात् तत्र गतं। तो यानि अस्मादेव सम्यक् एव उक्तं कविभिः संस्कृत गङ्गाधारा। तो यत्र कुत्रापि एषा धारा गन्तुं शक्नोति, किन्तु निश्चयेन सः जनः मनसा पिपासितः भवेत्, तस्य मनसि इच्छा भवेदेव, तस्य मनसि भावना भवेदेव संस्कृत अध्ययनस्य, संस्कृत पठनस्य, संस्कृत व्यवहारस्य। तो निश्चयेन एषा धारा, यतोहि वदन्ति न कि यदि प्रयासः सम्यक् कृतः अस्ति तो पाषाणे अपि ईश्वरः दृश्यते। भगवद्गीतायाम् एकं कथनमस्ति, न तु बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम्। तो अत्र बहवः आगताः सन्ति, ते सामान्यजनाः न सन्ति। एतत्तु मम सौभाग्यमपि अस्ति यत् अहं तादृशजनैः सह इदानीं वार्तालापं करोमि। ये कदाचित् 10 दिवसेषु पठित्वा बहु किमपि वदन्ति, एवं न ज्ञायते, एतत् श्रुत्वा एवं न ज्ञायते यत् कि तेषाम् एतद् अध्ययनं 20 दिवसात्मकमेव अस्ति। सम्भाषणस्य वा संस्कृतभाषाभ्यासस्य अध्ययनं 20 दिवसात्मकम् एव अस्ति तेषाम्। इदानीम् अहमपि श्रुतवान्, प्रहेलिका यथा आसीत्, भगिन्यः आसन्, अथवा गीतम् आसीत्, अथवा सरस्वती वन्दना आसीत्, एतत् सर्वं तेषां सम्भाषणं श्रुत्वा एवं ज्ञायते एव न यत् 20 दिवसात्मकं प्रशिक्षणं प्राप्य एते तथा वदन्तः सन्ति। एवं प्रतीयते एते 10-15 वर्षेभ्यः सस्य भाषाभ्यासं कुर्वन्तः वा सन्ति। तो निश्चयेन यावती भावना न भवति तावत् किमपि कार्यं न भवति, भावना प्रधानं भवति। और द्वितीया एषा वार्ता अपि अस्ति। जनाः वदन्ति, हाँ अस्मिन् प्रहेलिका प्रश्ने अहम् आसम्, प्रहेलिका उत्तमा आसन्। एका प्रहेलिका मयापि इदानीं स्मर्यते, अहं चिन्तयामि भवन्तः तस्य उत्तरं वदन्तु। प्रहेलिका बहु सरला एव अस्ति, किन्तु कदाचित् पठनं जातं स्यात् वा न जातं स्यात्, अश्रुतं स्यात्। क्वचित् प्रस्तरतुल्योऽस्मि, क्वचित् प्रस्तरतुल्योऽस्मि, क्वचित् च तरलं पुनः, क्वचित् वायुसमं सूक्ष्मं मां पश्यन्ति सदा जनाः। के वदन्ति? सर्वेषां म्यूट् अस्ति किम्? भवन्तः वायु पुनः एकवारं शृण्वन्तु। क्वचित् प्रस्तरतुल्योऽस्मि, क्वचित् च तरलं पुनः, क्वचित् वायुसमं सूक्ष्मं, मां पश्यन्ति सदा जनाः। जलमस्ति महोदय?
सम्यक्, उत्तमम् उत्तमम् धन्यवाद उत्तमम्। महोदय, वास्तवमस्ति। धन्यवाद धन्यवाद। इत्युक्ते मन्ये यद् बुद्धिः निश्चयेन वर्धिता अस्ति। सम्यक्, इदानीम् उत्तम अभ्यासः प्रचलति, उत्तमं वातावरणम् अस्ति। एतत्तु अस्माकं मीना महोदयाः प्रभावः अस्ति। सा तु अस्मान् बहु सम्यक् बहु सुन्दरं पाठयति। तद् मया उक्तमेव न पूर्वमेव कि एतद् परन्तु सतां सद्भिः सङ्गः कथमपि पुण्येन भवति। भवता भवतीनां वा मम वा तस्याः सर्वेषां किमपि न किमपि पुण्यकर्मणा फलमेव इदम् अस्ति। यत् वयं समागताः इदानीं सार्धं वार्तालापं कुर्वन्तः स्मः। जनाः वदन्ति एतद् संस्कृतं बहु प्राचीन भाषा अस्ति, प्राचीनतमा भाषा अस्ति, बहु तदस्ति, प्रौढभाषा अस्ति, कठिना भाषा अस्ति। किन्तु यदि जनाः वदन्ति, बालः अपि वदति तु कथं कठिना स्यात्, कथं प्रौढा वा स्यात्। चिन्तयन्तु, आदिकविना महर्षि वाल्मीकिना स्वस्य काव्ये श्रीमद् रामायणे वर्णितं यत् एकः वनवासी, वनवासी मने वन प्रदेशे निवासं या करोति सः वनवासी, तादृक् जनः संस्कृतं वदति। नाम्ना सर्वे परिचिताः न सन्ति। यदा भगवान् हनुमान् तत्र लङ्कां प्रविशति सीता अन्वेषण संदर्भे, यदा तां पश्यति, सीता मातरं पश्यति, तो सः विचारयति अहं कया भाषया अनया सह संवादं करोमि, सीतया सह कया भाषया संवादं करोमि। यतोहि यदि अहं संस्कृतं वदिष्यामि तो एषः कदाचित् एतत् न चिन्तयेत् कि एषः हनुमान् नास्ति, एषः तु रावणः अस्ति। सः तद् रूपपरिवर्तनं कृत्वा मां वञ्चयन् अस्ति। तदानीं महर्षि वाल्मीकिना श्रीमद् हनुमता मुखेन निष्कासितम् अथवा शब्दः उक्तः, यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति। यदि अहं रावण इव द्विजाति वदन्ति न, ब्राह्मण द्विजाति पक्षी अपि भवति, द्विजाति सरीसृपाः अपि भवन्ति। पूर्वम् अण्डज भवन्ति, पुनः तेषां शरीरं निर्गच्छति। तो तत्र द्विजाति संदर्भे ब्राह्मण इत्युक्ते रावणस्य व्याख्यानम् आयाति कि यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृतां, यदि अहं संस्कृत भाषा प्रयोगं करिष्यामि तो कदाचित् सीताजी तद् वचनं श्रुत्वा भीता न भवेत्, भयाक्रान्ता न भवेत्। अस्मात् सा बहु विचारं कृत्वा पुनः तथा अवोचत्। तो निश्चयेन यदि संस्कृतम् एवमस्ति, महर्षि वाल्मीके काव्ये वा तत्समये अपि संस्कृतं सामान्यजनाः अपि जानन्ति स्म। केवलं राजपुरुषाः एव न, केवल राजानः एव न, सामान्य जनता अपि जानाति स्म। लोकव्यवहारे संस्कृतम् आसीत् एव। तत्तु मध्यकाले यवनाक्रान्तीणां यदा आक्रमणं जातं तस्मिन् सन्दर्भे एतत् सर्वं जातं। तद् बहु किमपि न अत्र व्याख्यातव्यं। किन्तु यदि वयं मन्यामहे यदि संस्कृतम् अति प्राचीनतमा भाषा अस्ति तो वयं नूतनाः कुत्र? वयमपि तु पुरातनाः। अर्जुन भगवन्तं श्रीकृष्णं तत्र वदति, त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानम्। तो तस्य अंशी अस्ति, वयम् अंशाः, वयं तस्य भागाः एव। तो वयं कुत्र नूतना, वयमपि तु पुराणः।
तो यदि पुराणी भाषा संस्कृतम अस्ति, प्राचीनतमा भाषा संस्कृतम अस्ति, तो वयं नूतना न, वयमपि तु पुरातना, ते तया सह अस्माकं सम्पर्कः संसर्गः सर्वमस्ति। तो वयं कथं वक्तुं न पारयामः, कथम् अस्माकं मनसि तदस्ति, चिन्ताभावः दृश्यते, दरिद्रता दृश्यते संस्कृतं वक्तुं, वा प्रयासः कथं न क्रियते अस्माभिः। भगवान् भगवद्गीतायां वदति, न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। इत्युक्ते न तु एवम् एव अस्ति यत् न त्वेवाहं जातुनासं, न तु एवम् अस्ति कि न त्वम् आसीः पुरा काले, न अहम् आसम्, न इमे जनाधिपाः, इमे राजानः न आसन्, न एवम् अस्ति कि इदानीं न स्मः वयं सर्वे, एवमपि नास्ति यत् अग्रे अपि न भविष्यामः। अग्रे अपि इत्युक्ते अस्माकं स्थितिः पूर्वकाले अपि आसीत्, इदानीमपि अस्ति, अग्रे अपि भविष्यामः वयं सर्वे। तो एतद्दृष्ट्या अपि संस्कृतम् अस्माभिः सह सम्पृक्ता एव अस्ति, अस्माकं सम्पर्के अस्ति एव। यतोहि संस्कृतं यदि पूर्वमासीत् तो वयमपि तु पूर्वे आसम्, वयमपि आस्मः, इदानीम् अस्ति तो वयमपि इदानीमपि स्मः, अग्रे यदि भविष्यति तो वयमपि भविष्यामः एव। अस्मात् न भेतव्यं, न चिन्तितव्यं, केवलं व्यवहारः कर्तव्यः। व्यवहारः तदा ये भविष्यति यदा अस्माभिः एतत् चिन्ता न करणीया, संकोचः न करणीयः, ये पुरतः कः स्थितः अस्ति, कुत्र अस्माभिः संस्कृतं वक्तव्यं, कुत्र न वक्तव्यम्, एतत् सर्वं विहाय अस्माभिः संस्कृतस्य व्यवहारः कर्तव्यः। संस्थानस्य बहुशः धन्यवादः। एतादृशाः योजनाः तन्माध्यमेन अग्रे जायमानाः सन्ति। गृहं गृहं प्रति संस्कृतं नयति संस्थानम्। संस्थानस्य अनेके कार्यक्रमाः भवन्ति। छात्राणां औत्सुक्यवर्धनाय अथवा छात्राणां सहयोगाय तस्य विभिन्नयोजनाः प्रचलन्ति, किन्तु इयं योजना मुख्यतः गृहं गृहं संस्कृतं या योजना अस्ति सा तु अस्याः योजनायाः एव नाम भवेत्। अहं सुझावं न ददामि, अहं केवलं स्वस्य मन्तव्यं वदामि, यतोहि एषा योजना गृहे भूत्वा एव जनाः अस्याः लाभं स्वीकुर्वन्ति। क्वचित् बङ्गतः आगतः, क्वचित् काचित् पुण्यनगरात् पूणा नगरात् आगता अस्ति भगिनी, कश्चन बङ्गदेशात् आगतः अस्ति, तो केचन विदेशीयाः अपि पठन्ति अत्र आगत्य। क्वचित् अस्माभिः गमनं न क्रियते, पुनरपि तेषां गृहं प्रति संस्कृतं गच्छति। तो एषः उत्तमः माध्यमः अस्ति, उत्तमः प्रयोगः अस्ति, उत्तमा योजना अस्ति। संस्थानं दिनं दिनम् एतत् चालयेत्, अग्रेपि प्रवर्तेत् अस्यां दिशि। मम शुभकामनाः सन्ति सर्वेषां कृते, ये अस्मिन् कर्मणि लग्नाः सन्ति तेषां कृते एकः विचारः अस्ति कि केवलं पठित्वा अग्रे स्वस्य ज्ञानस्य तद् न संकोचं न कुर्वन्तु, अग्रेपि प्रसारयन्तु, यतोहि व्यये कृते वर्धते एव नित्यं विद्याधनं सर्वधनप्रधानं। यावत् दास्यन्ति ततोपि अधिकं प्राप्स्यन्ति। अस्मात् यत् किमपि अर्जितं तद् अग्रे वितीरयन्तु, प्रसारयन्तु, तस्य प्रकाशे अन्यान् प्रकाशमानं कुर्वन्तु इत्येव उक्त्वा सर्वेषां कृते धन्यवादं समर्प्य अहं विरमामि। धन्यवादः। महोदयस्य कथनस्य सारमहं सूत्ररूपेण वक्तुमिच्छामि। ग्रामे नगरे समस्त राष्ट्रे रचयेम संस्कृत भवनम्,
रचयेम संस्कृतभवनम् इति धियाम् अभिलक्ष्य सादरं धन्यवादान् व्याहरामि। भवदीय मार्गदर्शनं प्राप्य वयं पाथेयरूपेण स्वीकृत्य कार्यं करिष्यामः। पुनः पुनः धन्यवादाः। धन्या भारत भूरेशा, धन्या अस्माकं परंपरा। समागतेभ्यः धन्यताम् आविष्कर्तुम् अतीव कुशलतया ऑनलाइन संभाषण योजनायाः अस्याः प्रशिक्षिकां पूजा भगिनीम् आह्वयामि यत् आगतानाम् अतिथीनां धन्यवादं प्रस्तौतु इति। पूजा भगिनी। म्यूट् अस्ति भवति। क्षम्यताम्। इदानीं नमस्कारः सर्वेभ्यः। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः तत्त्वेन सञ्चालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन संस्कृत कक्षाः समाचर्यते। तस्य अन्तर्गते आयोजिते अस्मिन् कार्यक्रमेऽस्मिन् भवतां सर्वेषां स्वागतम् अभिनन्दनम्। अद्य अस्माकं परं सौभाग्यं यत् संस्कृतस्य परमविद्वांसः अस्मन्मध्ये समागताः तथा च अस्माकं कार्यक्रमस्य मुख्यवक्ता अपि श्रीमन्तः कृष्णकुमार महोदयः। महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। अनन्तरं सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः श्री विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। संस्थानेन सञ्चालितायाः समग्र भाषा शिक्षण योजनायाः यः पर्यवेक्षणं करोति तस्मै योजना सर्वेक्षकाय श्री भगवान सिंह चौहान महोदयाय हार्दं धन्यवादं विज्ञापयामि। अनन्तरं समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृशः प्रशिक्षण प्रमुखेभ्यः सुदिष्टकुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने कक्षा प्रबन्धने प्रशिक्षक प्रबन्धने च निरन्तरेभ्यः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैथाणी महोदयेभ्यः श्री दिव्यरंजन महोदयेभ्यः श्री राधा शर्मा इत्येभ्यः हार्दं धन्यवादं विज्ञापयामि। अनन्तरं सत्रसञ्चालने सहकृतवद्भ्यः महेन्द्र मिश्रः, मीना, दीपमाला, विष्णुकुमार एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमेऽस्मिन् मङ्गलाचरणं, गीतिका, प्रतिभा प्रदर्शनम् इति एतेषु भागं ग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। एकवारं पुनः पौनः पुण्येन पुनरेकवारं सर्वेभ्यः सादरं धन्यवादः। नमस्कार। नमो नमः। पूजा भगिन्यै कृते अपि अहं सादरं धन्यवादं वितनोमि। वयम् इदानीं यथा जानीमः एव वयं कार्यक्रमस्य आन्तयं प्राप्तवन्तः। सत्रमिदं भवतां समागतानां समुपस्थित्या प्रतिभागिनां सहभागितया ज्येष्ठानां मार्गदर्शनेन प्रशिक्षक बान्धवानां सहयोगेन च सम्पन्नम्। तावत् शान्तिमन्त्राय सूचना प्रदानाय च अहं दीपमाला भगिनीम् आह्वयामि। अत्र आगत्य शान्तिमन्त्रं सूचना प्रदानं च कुर्वन्तु इति। दीपमाला भगिनी। आम्, सर्वेभ्यो नमो नमः। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी। सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलाधितिसारा। छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः।
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।